सर्वपापहरं शुभः स्वर्गस्वक्रतुवैष्णव्या स्नानं भवन्तु तेन दोः उष्णकपरमं पवित्रं पुण्यज्योतिषमण्डितः जीवनं सर्वपापघ्नं स्नानं भवन्तु तेन दोः गण्डक्या शोभनं शैवं शीतलं सुमनोहरः सर्वपापहरं वारि स्नानं भवन्तु तेन दोः। सागरं सरितसरब्बा सर्वस्तोत्रनदो सदा रत्नोतदेश पापघ्ना सहस्रे स्नापयन्तु ते। सुरा स्वागमापि चिन्तन्तः ब्रह्मा विष्णु महेश्वरः यमगङ्गानपूर्णेनाद्यनं कलशन्नतः मनुस्वामभिचिन्तन्तो भक्तिमनासुरेश्वरी मेघाम्बोपरिपूर्णेन द्वितीयं कलशन्नतः सारस्वतेन तोयेन सम्पूर्णेन सुरेश्वरी विद्याधरा विचिन्तन्तो तृतीयं कलशन्नतः शक्राद्यादा विचिन्तन्तो लोकपाला समागताः सागरदत्तपुण्येन चतुर्थं कलशन्नतः वाणिरङ्गपरिपूर्णेन पद्मरेणु सुगन्धिना पञ्चम्यमभिचिन्तन्तो नागाश्च कलशन्नतः हिमवद्रामुकुटाद्याजा विचिन्तन्तो पर्वताः यक्षरदकपुण्येन षष्ठेन कलशन्नतः सर्वतीर्थाम्बुपुण्येन कलशेन सुरेश्वरी सप्तम्यमभिचिन्तन्तो सप्तये सप्तकेतराः वसवस्वाभिचिन्तन्तो कलशेमष्टमेन्नतः अष्टमङ्गलसंयुक्ते दुर्गे देवी नमस्तु कार्तिकेय नमस्तुते। अष्टम कुंभाभिषेक जलेन कार्तिकेश्वराय।